उषासो सर्वक्षन्तु भद्राः वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा ओं महा ओं जना ओं सभा ओं सत्यं तत्रवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ओं आपो ज्योतिरसो नमः ब्रह्मा भूर्भुवस्सुवः ओं नमो नारायणाय ओं नमः शिवाय गंगाद्या कपिला सर्वतीर्था सकेता सत्तो स्वस्ति श्री ओं शुभकृत्नावतमत्तरस्य दक्षिणायने शरदृतौ कन्या अर्घ्ये अद्याः एताश्वेजमासे शुक्लपक्षे ओं अद्याः सप्तम्यां तिथौ भानुवात्तारयुक्तायां शुभपुण्यतिथौ अस्मिन् सन्निधाने शारदामहोत्सवाचरणाङ्गतया एताः आगतानां समष्टि भक्तहृदाय महाजनानां सेवार्थीनां ग्रामस्थमहाजनानां च शारदाम्बाः पूर्णानुग्रहप्रसादेन भविष्यतिकाले सर्वेषाम् ऐक्यमतपूर्वक ओं अदाष्टजीवनयोग्यता सिद्ध्यर्थं बिंब प्रतिष्ठापना पूजाराधनाख्यं कर्म करिष्ये आगमार्थं देवानं गमनार्थं पुराक्षरा गुरुघण्टारवन्दस्यदेवरात्वानलाञ्छनं घण्टाराधनं समर्पयामि सीतामतरण्णां शुभ्रवर्णां प्रेत्रां करत्रकलशुद्योतोत्पलाभीत्यभीष्टां विधिहरिहररूपां सेन्दुकोटिरचूडां भक्तितसीतरघोरां जाह्नवीं नमामि गंगा भागीरथ्यै नमः कलशस्य मुखे विष्णुकण्ठे रुद्रसमाक्षिता मूले तत्र स्थितो ब्रह्मा मध्ये नाट्यगणात्प्रदा कुक्षौ प्रसागरा सर्वे सप्तद्वीपावसुन्दरा ऋग्वेदोत यजुर्वेदस्सामवेदो अथर्वणा अन्यैस्तस्तहितात्मर्वे कलशान्तु समाश्रिता तत्र गायत्री सावित्री शान्ति पुष्टिकरी तदा आयान्तु कर्मसिद्ध्यर्थं निर्लक्ष्यकारका सर्वे समुद्रातलीलातीर्थानि जलदानदा गंगे जमुने चैव गोदावरी सरस्वती धर्मदे सिन्धु कावेरी कलशेऽस्मिन् सन्निधिं कुरु सीतामकरनिषण्णां शुभ्रवर्णां त्रिनेत्रां करत्कृतकलशुद्धोत्पलाभीत्यभीष्टां विधिहरिहररूपां सेन्दुकोटिरचूडां भक्तितधिररूपां जाह्नवीं तां नमामि गंगा भागीरथ्यै नमः नमस्करोमि शङ्खं चन्द्रार्कदैवत्वं मध्ये वरुणदेवता पृष्ठे प्रजापतिं चैव अग्रे गंगा सरस्वती त्वं सागरोत्पन्नो विष्णुना विद्युतकरे पूजितः सर्वदेवैश्च पाञ्चजन्यनमोऽस्तुते गर्भादेवारी नारीणां विशीर्यन्ते सहस्रधा पूर्णादेन पाताले पाञ्चजन्यनमोऽस्तुते ॐ नमस्करोमि तं पृथिव्यात् परे गन्धं तम् आकाशात् परे पुष्पं यं वायुवात् परे धूपं ब्रह्मज्ञात् परे दीपं त्वम् अमृतात् परे अमृतोपहारं त्वं परमात् परे पञ्चोपचार्या अभ्यन्तरशुचिः ओं शेषप्रिरज्या हृदयस्थिरं पङ्कजमष्टवक्त्रं सकेसरं करणिकमध्यनाडं मुङ्गुष्टमात्रं मनयो वदन्ति ध्यायेत्यविष्णुं पुरुषं प्राणं हृदयकमलमध्ये सूर्यबिम्बातरस्तं सकलभुवनबीजं सृष्टिसंहारहेतुं निरतिशय सुखात्मज्योतिषाहं स्वरूपं परममुनिनिवासं चिन्तयेत् आत्ममूर्तिम् आराधयामि मणिसन्निभ आत्मलिङ्गं मायापुरे हृदयपङ्कजसन्निविष्टं श्रद्धानदी विमलचित्त जलाभिषेकैः नित्यं समाधिकुसुमैरपुनर्भवाय ओं देवी सर्वजगन्माता यावत् पूजा अवसानकं तावत् त्वं प्रीतिभावेन बिम्बेऽस्मिन् सन्निधिं कुरुश्चिरो भव सुप्रसन्नो भव ओं कराकेताः ओं आत्माराधनं समर्पयामि उत्तप्तोज्ज्वलकाञ्चनेन रचितं कुन्दाङ्करङ्गस्थलं शुद्धस्फाटिकविद्दिकाविरचनैः स्तम्भैश्च हेमैः शुभैः द्वारैः चामररत्नराजखचितैः शोभावैः मण्डपैः तत्राण्यैरविचक्रशङ्करवलैः प्रोद्भादिकैः मुक्तिकैः मुक्ताहारविलम्बमण्डपयुतैः वज्रैश्च सोपानैः नानारत्नविनिर्मितैः कलशैः अत्यन्तशोभावहं माणिक्योज्ज्वलरीपरीप्तिरचितं लक्ष्मीविलासात्पदं ध्यायेन्मण्डपवर्जनेषु स्थलेषु एवं विधं साधकः मण्डपध्यानं समर्पयामि ओं गृह वै प्रतिष्ठा सूक्तं तत्तत्प्रतिष्ठितमया वाचा शुद्धव्यं तस्मात् गृहाणि वै नानाधिगमिषति गृहाहि पशूनां प्रतिष्ठा अप्रतिष्ठा सुप्रतिष्ठितमस्तु ओं तद्याः एताः देवताभ्यो नमः वाराराधनाख्यं कर्म करिष्ये ओं पूर्वद्वारश्री नमः मेधायै नमः प्रज्ञायै नमः ओं दक्षिणद्वारश्री नमः
जयायै नमः विजयायै नमः पद्मद्वारश्री नमः गंगायै नमः यमुनायै नमः उदरद्वारश्री नमः नृत्यै नमः श्रुत्यै नमः मध्ये श्री शारदाम्बायै नमः द्वारपूजनं समर्पयामि ओम गंगुरुभ्यो नमः ओम गंगणपतये नमः ओम आधारशक्त्यै नमः ओम मूलप्रकृत्यै नमः ओम कूर्माय नमः ओम प्रतिज्ञै नमः ओम ब्रह्मणे नमः ओम वास्तुपुरुषाय नमः ओम रत्नदीपाय नमः ओम वर्णमण्डपाय नमः ओम मणिमण्डपाय नमः ओम धर्ममण्डपाय नमः ओम ज्ञानमण्डपाय नमः ओम वैराग्यमण्डपाय नमः ओम ऐश्वर्याय नमः ओम अनीश्वर्याय नमः ओम अव्यक्तविग्रहाय नमः ओम आनन्दकन्दाय नमः सम्मिल्नाडाय नमः ओम अग्न्यात्मनेदलाय नमः ओम पृथिव्यात्मनिवेशाय नमः कर्कमण्डलाय नमः कामप्रदाय शूर्जलात्मिकाय नमः वन्यमण्डलाय दशकलात्मिकाय नमः ओम संसत्वाय नमः ओम ब्रह्मरजत्यै नमः ओम तमतमत्यै नमः ओम मन्मायाय नमः ओम आत्मिकाय नमः अंतरात्मिकाय नमः परात्मिकाय नमः ईटदेवताभ्यो नमः ओम नवशक्तिपूजनं करिष्ये ओम तद्यातेका ओम पदामेधायै नमः ओम प्रज्ञायै नमः ओम प्रभायै नमः ओम विद्यायै नमः ओम धीरे नमः दुत्ते नमः प्रत्ये नमः बुद्धे नमः विद्येश्वर्ये नमः ओम नमो भगवत्यै ओम तदा विद्या अधिष्ठात्री शारदाम्बा भगवतीं अत्रैव योगपद्मपीठात्मिकायै नमः वर्णमयपीठं कल्पयामि स्वात्मदौत्रां रुद्धं स्वामध्ये परमेश्वरि आरण्याम्यवहव्याशु ओम बिंबे आवाहयाम्यां असूनीते पुनरस्माकं चक्षुः पुरप्राणं ह्यनोति भोगं योग पश्येम सूर्यमध्यरं तमन्मदे मृडयानस्पत्ति पुनर्नो असुं पृथिवी ददातु पुनर्देवी पुनरन्तरिक्षं पुनर्नपूषा तन्नं ददातु पुरपूषा बुद्ध्या अयागं स्वस्ति ओम आं ह्रीं क्रों यरलवशसस्रहों संहंसः शारदाम्बा प्राणाय प्राणाः ओम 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 ह्रीं ब्रह्मां ह्रीं क्रों यरलव शतस्थहों संहंसः सरस्वती देवता जीवयश्चिरा ओम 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 आं ह्रीं क्रों यरलवशतस्थहों संहंसः अस्याः विद्या अधिष्ठात्रे शारदाम्बां सर्वेन्द्रियाणि बिम्बमध्ये हस्तितानि दिव्यामध्येजो वायुराकाशत्कायि शब्दस्पर्शरूपरसगन्ध श्रोत्रत्वचक्षुरिक्वाघ्राण वाक्पाणिपादवायुपस्थ वचन विहरण विसर्ग आनंद मनो बुद्धि अहंकार चित्त ज्ञानांतरात्मकाय यही वागत्य नाग कुर्मकल दत्तधनंजयादयः बिम्बध्ये सरस्वतीं सुखं चिरं चिष्टं स्वाहा आवाहितो भव संस्थापयामि सन्निहिता भव अवलुण्ठयामि अमृतकरणो भव व्याप्तो भव सुप्रसन्नो भव क्षमस्व ब्रह्मवत्नी च विद्ये विद्येश्वरी धीमहि तन्नो वाणी प्रचोदयात् ब्रह्मवत्नी च विद्ये विद्येश्वरी तन्नो वाणी प्रचोदयामि दूर्वाङ्कुरसमायुक्तं गन्धादिसमनोहरं मधुपर्कं मया दत्तं नारायणि नमोस्तुते मधुपर्कं समर्पयामि ओं स्नानं पञ्चामृतं देवी भद्रकाली जगन्मयि भद्रान्वेदितं तुभ्यं विश्वेश्वरी नमोस्तुते पञ्चामृतस्नानमिदं समर्पयामि पंचामृतदानान्तरे षडो देवी सरस्वती वाजेर्वाजिनीवती धीनामवित्र्यवतो भारती पवमानस्य सरस्वती इडामहि इमं नो यज्ञभागं तिस्रो देवी सुमेषदः शुद्धोदगत्तान्विदं समर्पयामि ॐ तद्याः पत्रं गृहाण देवेशि देवाङ्गसर्षन्दवम् ॐ विश्वेश्वरी महामाये नारायणी नमोस्तुते गोदावरी नमस्तुभ्यं सर्वाभीष्टप्रदायिनि सर्वलक्षणं भूते दुर्गा देवी नमोस्तुते चक्षुगानि समर्पयामि एताः श्री सरस्वत्यै नमः मुखदर्शनार्थे ॐ अद्याः एताः दर्पणानि च समर्पयामि मुदत्यं जातमेदं देवं महन्तिकेतव विषे विश्वाय सूर्यं दर्पणं समर्पयामि ॐ अद्याः एताः देवताभ्यो नमः गणन्दो महेतन उर्मिर्विभ्रदर्शने अभिदेवां अयास्याः ओं हस्तालङ्करणार्थे कङ्कणानि समर्पयामि ओं हिरण्यगर्भतमवत्सराग्रे भूतस्थिरारपत्नीकासीत् सराधारपृथिवीं तद्यां तस्मै वाताय विदेव ओं तदा नेत्रनिलनार्थे गज्जलम् ओं अद्य ओं तदा गज्जलानि समर्पयामि ओं अद्य एताः
ओम गज्जलं समर्पयामि पादांगुलीयकानि समर्पयामि ओम अद्याकारग्राके रक्षार्थे कंकणं समर्पयामि ओम अद्याएताकं तन्मनोभान्मन्ये ज्योतिष्मदवतो रक्षयात्प्रदान् अनुर्वणमय योगोवामको मनोर्भवजनयं दिनं ओम अदाएता घण्टावरणार्थे मङ्गलसूत्राणि समर्पयामि ओम नानारत्नयत्राढ्यान् वलयान् सुमनोहरान् अलङ्कारान् गृहाणत्वं मम अभीष्टप्रदा भव आभरणानि समर्पयामि ओम अद्याद्वारां नित्योत्ताङ्गेश्वरीं ईश्वरीं सर्वभूतानां स्वामिहोपये श्रियम् ओम अदा दिव्यगन्धं सचित्रचित्रं चित्रयं तमध्ये चित्रक्षत्रचित्रमं वयोधां चन्द्रं रविं गुरुवीरं बृहन्तं चन्द्रं चन्द्राविगणतेयुवत्वा हरिद्राकुङ्कुमं समर्पयामि ओम अद्याः बिल्ववृक्षकृतावास बिल्वपत्रप्रियेषुभे बिल्ववृक्षसमुद्भूतो गन्धां च प्रतिगृह्यताम् अक्षरान् शुभरान् देवी हरिद्राचूर्णमिश्रितान् प्रतिगृह्णीष्वकौमारी दुर्गादेवी नमोऽस्तुते ओम अद्या अक्षरान् समर्पयामि मारुती बिल्वमन्दारा कुन्दजातविष्ठितं पुष्पविहाणदेवेशि सर्वमङ्गलदा भव शिवपत्नी शिवे देवी शिवभक्तभयामे रोडपुष्पं मया दत्तं देवेशी प्रतिगृह्यताम् ओम पुष्पाणि च समर्पयामि ओम एका देवताभ्यो ओम राजेता श्रीगारे ओम हर्षणार्थे सिन्दूरं समर्पयामि ओम कद्याजेता देवताभ्यो नमः ओम रूपाय नमः नारदाय नमः गाढ्यै नमः कुशवाहिन्यै नमः विलोलिन्यै नमः नेत्राय नमः त्रय्यै नमः त्रेतामयाय नमः शक्तिन्यै नमः चक्रिण्यै नमः घोराय नमः कराळिन्यै नमः मालिन्यै नमः मत्यै नमः भव्यै नमः पुस्तकधारिण्यै नमः वीणाधरायै नमः ओम भारत्यै नमः नामार्चनं समर्पयामि एता देवताभ्यो नमः वनस्पतिरसोत्पन्ना गन्धाढ्यो लोकोत्तमा आश्रय सर्वदेवानां नैवेद्यं रक्षस्व ओम भूर्भुवस्सुवः कर्तव्यवरेण्यं भर्गो देवस्य देवेयो योरप्रचोदयात् सहस्रारोहं फट् तं सहस्रारोहं फट् व्रतस्तापिता ओम प्रत्यन्तवृत्तिरभिषञ्जां तस्य भूतेषु गुहायां सर्वलोकान्कारवृषप्रा अमृतो वस्त्रवसी स्वाहा पूर्वापोषणं समर्पयामि शारदाम्बायै ओम जुहोमि स्वाहा ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ज्ञानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा हरदेवतायै नमः व्रतस्तापित इमानि वा राजपिष्ठानि अध्याय खण्डशर्करा कारिमा ओम खर्जूरादि इष्टद्राक्षाफलानि च समर्पयामि निवेदयामि प्राणापारव्यानोदानसमानः महानैवेद्यं समर्पयामि ओम यः ओम ऐं क्लीं सौः सौः क्लीं ऐं ओम नमः अमृतापिता नमसे स्वाहा उत्तराभूषणं समर्पयामि निर्माल्यदेवता पुष्पधारिण्यै नमः नैवेद्यानि विसर्जयामि
ददातु कुबेराय वैश्रवणाय महाराजाय नमः पर्याप्तनित्यै सर्वमेव तेना अप्नोति सर्वं जयते स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिं महिषा गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः ಇವತ್ತಿಗೂ ಹಾಗೆ ಮೂಲ ನಕ್ಷತ್ರದ ಅಧಿಷ್ಠಾತರಾದಂಥವಳನ್ನು ಇವತ್ತಿಗೆ ಬೆಳಿಗ್ಗೆ ಪ್ರತಿಷ್ಠಾಪನೆ ಮಾಡಬೇಕು. ಸ್ವಲ್ಪ ನಮಗೆ ಸಮಯ ವಿಳಂಬ ಆದದ್ರಿಂದ ಈಗ ನಾವು ಸಂಕ್ಷಿಪ್ತವಾಗಿ ಆರಂಭದ ಪೂಜೆ ಮಾಡಿದ್ದೇವೆ. ಇನ್ನು ನಮಗೆ ಮಧ್ಯಾಹ್ನದವರೆಗೆ ಟೈಮ್ ಉಂಟು. ಅದರಿಂದ ಬಾಕಿದ್ದೆಲ್ಲ ನಿಧಾನವಾಗಿ ಇನ್ನು ನಾವು ಕಲ್ಪೋಕ್ತ ಪೂಜಾದಿಗಳನ್ನೆಲ್ಲ ನಿಧಾನ ಮಾಡಿದ್ದೇವೆ. ಯಾಕಂದರೆ ಬಾಕಿ ಕೆಲಸವೂ ಆಗಬೇಕು, ಯಾರಿಗೂ ಸಮಸ್ಯೆ ಆಗಬಾರ್ದು. ಅಂತಹ ವಿದ್ಯಾ ಅರಿಷ್ಟ ದುರ್ಗತಿಗೆ ಮಾಡಲ್ಪಟ್ಟಿದ್ದ ಬೆಳಕಿನ ಪ್ರತಿಷ್ಠಾಪನಾ ಪೂಜೆಯಿಂದ ಆಕೆಯು ಸಂತುಷ್ಟಳಾಗಿಕೊಂಡು ಇನ್ನು ಮುಂದೆ ಆಗುವಂತಹ ಎಲ್ಲ ಕರ್ತವ್ಯಗಳನ್ನು ಯಾವುದೇ ರೀತಿಯ ತೊಂದರೆಗಳೂ ಇಲ್ಲದೆ ಎಲ್ಲ ಸಂತೋಷದಿಂದ ನಡೆಸಿಕೊಂಡು 10 ಜನರ ಸಂತೋಷಕ್ಕೆ ಅದು ಕಾರಣವಾಗಿ ಆ ಮುಖೇನವಾಗಿ ಎಲ್ಲರಿಗೂ ನೆಮ್ಮದಿಯ ಬದುಕನ್ನು ಅನುಗ್ರಹಿಸ್ತಾ ಸದಾಕಾಲ ಸಂರಕ್ಷಣೆ ಮಾಡಬೇಕು ಅಂತ ಎಲ್ಲರೂ ನಾವು ಸಮಷ್ಟಿಯಾಗಿ 10 ತಾಯಿ ಮಕ್ಕಳು ಒಂದೇ ತಾಯಿ ಮಕ್ಕಳಂತೆ ಪ್ರಾರ್ಥಿಸುವುದು. ಸಾಧ್ಯ ಇದ್ದರೆ ನಾನು ಹೇಳಿದ ಹಾಗೆ ಹೇಳಿ. ಸರಸ್ವತಿ ನಮಸ್ತುಭ್ಯಂ ವರದೆ ಕಾಮರೂಪಿಣಿ ವಿದ್ಯಾರಂಭಂ ಕರಿಷ್ಯಾಮಿ ಸಿದ್ಧಿರ್ಭವತು ಮೇ ಸದಾ ಶಾರದಾಂಬೋಜೆ ವದನಾಂಬುಜೆ ಸರ್ವದಾ ಅಸ್ಮಾಕಂ ಸನ್ನಿಧಿ ಕ್ರಿಯಾತ್ या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै नमो नमः शारदांबे चरणारिको गोविंदानि गोविंद शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावे क्षमस्व. अनेन प्रतिष्ठापना पूजाराधनेन वाग्देवताः ಸಂಸ್ಕೃತಿಕರ ವೇದಿಕೆಯಲ್ಲಿ ಈ ವರ್ಷದ ಭಜನಾ ಕಾರ್ಯಕ್ರಮಕ್ಕೆ ಚಾಲನೆ ಕೊಟ್ಟಿದ್ದಾರೆ ಶ್ರೀಮತಿ ಪ್ರಸಾದ್ ಮತ್ತು ಶ್ರೀ ವೆಂಕಟೇಶ್ವರ ದಂಪತಿಗಳು ಶ್ರೀ ಕೃಷ್ಣ
పాడు
या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्ते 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 नमो नमः कटिला करटो मेरे पीछे अम्मा गमजामी दुष्टार नरुंदिरो कटिला करटो मेरे पीछे अम्मा गमजामी दुष्टार नरुंदिरो कटिला करटो मेरे पीछे अम्मा गमजामी दुष्टार नरुंदिरो कटिला करटो मेरे पीछे अम्मा गमजामी दुष्टार नरुंदिरो
ಶೇಖರ ತ್ರಿಶೂಲಾಧರ ಚರ್ಮಾಂಬರಧರ ಚರ್ಮಾಂಬರಧರ ಗಿರಿಜಾರಮಣ ಶಂಕರ ಗಂಗಾಧರ ಈಶ್ವರ ಗಿರಿಜಾರಮಣ ಶಂಕರ ಗಂಗಾಧರ ಈಶ್ವರ ಶಂಭೋ ಶಂಕರ ಸಾಂಬ ಸದಾ ಶಿವ ಶಂಭೋ ಶಂಕರ ಸಾಂಬ ಸದಾ ಶಿವ
ಚಂದ ಶಾರದಮ್ಮ ನಿನ್ನ ನೋಡಲೆರಡು ಕಣ್ಣು ನನಗೆ ಸಾಲದಮ್ಮ. ಎಂಥ ಅಂದ ಎಂಥ ಚಂದ ಶಾರದಮ್ಮ ನಿನ್ನ ನೋಡಲೆರಡು ಕಣ್ಣು ನನಗೆ ಸಾಲದಮ್ಮ. ಕೋಟಿ ಜನ್ಮ ಬರಲಿ ನನಗೆ ಶಾರದಮ್ಮ. ಅಭಯ ಹಸ್ತ ನೋಡಿ ಜೀವ ಕುಣಿಯಿತಮ್ಮ ನಿನ್ನ ಪಾದ ಕಮಲದಲ್ಲಿ ಶಿರವು ಬಾಗಿತಮ್ಮ. ನಿನ್ನ ಪಾದ ಕಮಲದಲ್ಲಿ ಶಿರವು ಬಾಗಿತಮ್ಮ. ಎಂಥ ಅಂದ ಎಂಥ ಚಂದ ಶಾರದಮ್ಮ ನಿನ್ನ ನೋಡಲೆರಡು ಕಣ್ಣು ನನಗೆ ಸಾಲದಮ್ಮ. ಎಂಥ ಶಕ್ತಿ ನಿನ್ನಲ್ಲಿದೆಯೋ ಶಾರದಮ್ಮ ನಿನ್ನ ನೋಡಿ ಹಾಡುವ ಆಸೆ ನನಗೆ ಬಂದಿತಮ್ಮ.
ಶುಭವಿದು ಶೋಭನ ಹರಿಗೆ ಶುಭವಿದು ಶೋಭನ ಸಿರಿಗೆ ಶುಭವಿದು ಶೋಭನ ಹರಿಗೆ ಶುಭವಿದು ಶೋಭನ ಸಿರಿಗೆ ಶುಭವಿದು ಶೋಭನ ಹರಿಗೆ ಶುಭವಿದು ಶೋಭನ ಶುಭವಿದು ಶೋಭನ ಹರಿಗೆ ಶುಭವಿದು ಶೋಭನ ಸಿರಿಗೆ ಶುಭವಿದು ಶೋಭನ ವರದ ಪುರಂದರ ಶುಭವಿದು ಶೋಭನ ವರದ ಪುರಂದರ ಶುಭವಿದು ಶೋಭನ ವರದ ಪುರಂದರ ಶುಭವಿದು ಶೋಭನ ವರದ ಪುರಂದರ ಶುಭವಿದು ಶೋಭನ ಹರಿಗೆ ಶುಭವಿದು ಶೋಭನ ಸಿರಿಗೆ ಶುಭವಿದು ಶೋಭನ ಹರಿಗೆ ಶುಭವಿದು ಶೋಭನ ಸಿರಿಗೆ ಇಂದಿನ ವಾರ ಶುಭವಾರ ಇಂದಿನ ಯೋಗ ಶುಭ ಯೋಗ ಇಂದಿನ ವಾರ ಶುಭವಾರ ಇಂದಿನ ಯೋಗ ಶುಭ ಯೋಗ ಇಂದಿನ ತಾರೆ ಶುಭ ತಾರೆ ಇಂದಿನ ಕರಣ ಶುಭ ಕರಣ ಇಂದಿನ ತಾರೆ ಶುಭ ತಾರೆ ಇಂದಿನ ಕರಣ ಶುಭ ಕರಣ ಇಂದು ಶ್ರೀ ಪುರಂದರ ವಿಠ್ಠಲರಾಯ ಇಂದು ಶ್ರೀ ಪುರಂದರ ವಿಠ್ಠಲರಾಯನ ಇಂದು ಶ್ರೀ ಪುರಂದರ ವಿಠ್ಠಲರಾಯ ಇಂದು ಶ್ರೀ ಪುರಂದರ ವಿಠ್ಠಲರಾಯನ ದರ್ಶನ ಫಲವೆನಗಾಯ್ತು ಸಂದರ್ಶನ ಫಲವೆನಗಾಯ್ತು. ಶುಭವಿದು ಶೋಭನ ಹರಿಗೆ ಶುಭವಿದು ಶೋಭನ ಸಿರಿಗೆ ಶುಭವಿದು ಶೋಭನ ಹರಿಗೆ ಶುಭವಿದು ಶೋಭನ ಸಿರಿಗೆ ಶುಭವಿದು ಶೋಭನ ವರದ ಪುರಂದರ ಶುಭವಿದು ಶೋಭನ ವರದ ಪುರಂದರ ವಿಠ್ಠಲರಾಯನಿಗೆ ಶುಭವಿದು ಶೋಭನ ಹರಿಗೆ ಶುಭವಿದು ಶೋಭನ ಸಿರಿಗೆ ಶುಭವಿದು ಶೋಭನ ಹರಿಗೆ ಶುಭವಿದು ಶೋಭನ ಸಿರಿಗೆ ಶುಭವಿದು ಶೋಭನ ಸಿರಿಗೆ ಶುಭವಿದು ಶೋಭನ ಸಿರಿಗೆ